इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य उत्तरप्रदेशस्य साहिबाबाद स्थलात् देशस्य प्रथमं प्रादेशिक रैपिड ट्रांजिट सिस्टम इति रैपिडेक्स नमो भारत रेलयानम् उद्घाटितवान्। प्रधानमन्त्रिणा अभिव्यक्तं यत् नमो भारत रेलयानमिदं नवीन भारतस्य नवयात्रां नवसंकल्पं च परिभाषयति। वित्तमन्त्रिणा निर्मला सीतारमण इत्यनया बहुपाक्षिक वैश्विक संस्थानां भूमिकायां संवर्धमानायां ऋणदुर्बलतायां च चिन्ता प्रकटिता। अशेषे हि देशे अद्य आरभ्य 5 दिवसीय दुर्गापूजोत्सवः समारब्धः। अपि च ICC इति क्रिकेट विश्वचषक प्रतिस्पर्धायां ऑस्ट्रेलिया पाकिस्तान दलयोर्मध्ये बेंगलुरु नगरे प्रतिस्पर्धा प्रचलति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य उत्तरप्रदेशस्य साहिबाबाद स्थलात् देशस्य प्रथमं प्रादेशिक रैपिड ट्रांजिट सिस्टम इति रेलयानम् उद्घाटितवान्। प्रथमे चरणे 17 किलोमीटरात्मिकी दूरता सम्पन्ना भविष्यति। अस्मिन् मार्गे गाजियाबाद, गुलधर, दुहाई रेलस्थानकानि भविष्यन्ति। देशस्य प्रथमं रैपिडेक्स रेलयानमिदं नमो भारत इत्यनेन नाम्ना ज्ञास्यते। श्रीमोदी अस्मिन् क्षेत्रीय रैपिड रेलयाने यात्राम् अपि कृतवान्। सहैव यात्रिभिः समं वार्तां विहितवान्। यात्रिणः स्वीय अनुभवान् अस्य रेलयानस्य सेवाविषयम् अपि कथितवन्तः। इयं रेलयान सेवा श्वः आरभ्य सामान्य नागरिकेभ्यः प्रारम्भा भविष्यति। अत्रावसरे प्रधानमन्त्रिणा बेंगलुरु मेट्रो सेवायाः पूर्वीय पश्चिम वीथेः खण्डद्वयं राष्ट्राय समर्पितम्। एते खण्डे स्तः वैयप्पन हल्लीतः कृष्णराजापुरापर्यन्तम् अपरञ्च केङ्गेरीतः चल्लाघट्टायां यावत् सार्वजनिक कार्यक्रमं सम्बोधयन् प्रधानमन्त्रिणा अभिव्यक्तं यत् भारतस्य एषा प्रथमा रैपिड रेलयान सेवा नमो भारत रेलयानमिदं नवीन भारतस्य नवयात्रां नवसंकल्पं च परिभाषयति। श्रीमोदी अवदत् यत् अस्य 10 वर्षस्य समापने अमृत भारत, वन्दे भारत, नमो भारत इत्येतेषां संयोजनं भारतीय रेलयान सेवायाः आधुनिक प्रणाल्याः प्रतिनिधित्वं करिष्यति। विदेश मन्त्रालयेन संसूचितं यत् भारतस्य द्वैपाक्षिक सम्बन्धानां स्थितिः भारते कनाडादेशीय राजनयिकानां बृहत्तमा संख्या तेषां च देशस्य आन्तरिक विषयेषु सतत हस्तक्षेपः नवदिल्ली ओटावयोः पारस्परिक राजनैतिक उपस्थितौ समानता आवश्यकी वर्तते। मन्त्रालयेन कथितं यत् नवदिल्ली एतस्य कार्यान्वयनस्य विवरणाय नित्यकार्यं कर्तुं च गतमासात् अस्मिन् प्रकरणे कनाडादेशीयेन प्रक्षेपणेन सह पक्षेण समं वार्तां साधयति। एतस्मिन् उल्लिखितम् अस्ति यत् समानतायाः कार्यान्वयने भारतस्य कार्याचरणं राजनयिक सम्बन्धेषु वियना कन्वेन्शन इत्यस्मिन् अनुच्छेद 11.1 इत्यनेन सह पूर्णरूपेण तर्कबद्धम् अस्ति। वित्तमन्त्रिणा निर्मला सीतारमण इत्यनया बहुपाक्षिक वैश्विक संस्थानां भूमिकायां संवर्धमानायां ऋणदुर्बलतायां चिन्ता प्रकटिता। अद्य नवदिल्ल्यां कौटिल्य आर्थिक संगोष्ठ्याः 23-2000 उद्घाटनसत्रे वित्तमन्त्री प्रावोचत् यत् संयुक्तराष्ट्र, विश्व स्वास्थ्य संगठन, विश्व व्यापार संगठन सादृशाः बहुपाक्षिक संस्थाः अद्य अल्पप्रभावात्मिकीयाः सन्ति। संवर्धमाने ऋणे चिन्तां प्रकटयन्ती वित्तमन्त्री निगदितवती यत् प्रशासनं सतर्कतया विश्वस्य विभिन्नेषु भागेषु एतादृशेषु प्रयोगेषु विचारं करोति येन माध्यमेन सकल ऋणं न्यूनीकर्तुं शक्यते। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र
अपि च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अद्य शारदीय नवरात्रेः षष्ठम दिवसो वर्तते। अस्मिन् दिने भक्ताः कात्यायनी देव्याः समर्चनां कुर्वन्ति। सा वीरतायाः, विजयश्च, ज्ञानस्य, सद्भावस्य च प्रतिनिधित्वं करोति। देवी कात्यायनी दुर्गा देव्याः उग्रस्वरूपस्य प्रतीकस्वरूपा अस्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी समेषामपि भक्तानां कृते देव्याः सकाशात् आशीर्वादं याचितवान्। धार्मिकोत्सवस्य अस्मिन् वातावरणे अशेषे हि देशे महाषष्ठीपूजायाः सहैव अद्यारभ्य 5 दिवसीय दुर्गापूजोत्सवः अपि समारब्धः। उत्सवस्यास्य समारम्भः कल्पराम्बायां दुर्गाप्रतिमायाः अनावरणेन एव समभवत्। अस्य समापनं विजयदशम्याः अवसरे नदीषु, जलाशयेषु च दुर्गाप्रतिमायाः विसर्जनेन भविष्यति। अवसरेऽस्मिन् समग्रे पश्चिमबङ्गाले उत्सवस्य वातावरणम् अस्ति। बांग्लादेशे अपि बहुषु मण्डपेषु महाषष्ठीपूजायाः आयोजनं क्रियते। प्रशासनेन एतदर्थं पूजास्थलेषु सुरक्षायाः व्यापक उपायाः प्रकल्पिताः सन्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य प्रातः सिंगापुरस्य व्यापार उद्योग मन्त्रिणा ग्यान किम योंग इत्यनेन समं मेलनं कृतवान्। एकस्मिन् सामाजिक सन्देशपटले डॉक्टर जयशंकरः लिखितवान् यत् चर्चेयं दीर्घावधिक प्रभाव सहयोगस्य नवीन क्षेत्रेषु केन्द्रिता आसीत्। विदेशमन्त्री अवोचत् यत् उभौ देशौ भारत सिंगापुर मन्त्रिस्तरीय सम्मेलने गोलमेज इत्याख्ये गोलोत्पीठिका सम्मेलने चर्चार्थम् उत्सुकौ स्तः। प्रधानमन्त्री नरेन्द्र मोदी संयुक्त राष्ट्र विश्व पर्यटन संघटनेन गुजरातस्य कच्छ जनपदस्य धोरडो ग्रामाय सर्वश्रेष्ठ पर्यटन ग्राम पुरस्कार प्रदाने प्रशंसां कृतवान्। श्रीमोदिना प्रोक्तं यत् असौ कच्छ क्षेत्रे ढोरडो ग्रामस्य समृद्ध सांस्कृतिक न्यासं प्राकृतिक सौन्दर्यं च प्रति प्रसन्नो वर्तते। असौ कथितवान् यत् पुरस्कारोऽयं न केवलं भारतीय पर्यटन क्षमताम् अपितु विशेषतया कच्छ जनानां समर्पणमपि प्रदर्शयति। अस्य मासस्य 28-29 च दिनाङ्के चन्द्रग्रहणं भविष्यति। यद्यपि चन्द्रः 28 दिनाङ्कस्य अर्धरात्रौ उपच्छायायां प्रविशति, परं तथापि छायाचरणं 29 दिनाङ्कस्य आदिमहोरासु समारप्स्यते। ग्रहणं सम्पूर्ण भारते अर्धरात्रौ दृग्गोचरी भविष्यति। इस्राएल हमास इत्यनयोः युद्धः 14तम दिवसे सम्प्रविष्टः। अद्य गाजा क्षेत्रस्य एकस्मिन् चर्च मध्ये विस्फोटः अपि समभवत्। सूचनानुसारं ग्रीक ऑर्थोडॉक्स सेंट पोर्फिरियस चर्च परिसरे केचन शरणार्थिनः मृताः उत व्रणिताः सञ्जाताः। गजा क्षेत्रस्य इदं प्राचीनतमं चर्चगृहम् अस्ति। एतद् अहली अरब चिकित्सालयस्य सन्निकटे वर्तते। इस्राएल वायुसेनया हमास आतंकी समूहस्य शताधिकानां परिचालन लक्ष्याणाम् उपरि आक्रमणं विहितम्। अस्मिन् गाजापट्टी क्षेत्रे कश्चन आतंकवादी अपि मारितः। ICC इति क्रिकेट विश्वचषक प्रतिस्पर्धायां ऑस्ट्रेलिया पाकिस्तान दलयोर्मध्ये बेंगलुरु नगरे प्रतिस्पर्धा प्रचलति। पाकिस्तान दलेन प्रथमं पणकं विजित्य कन्दुकक्षेपणं स्वीकृतम्। ह्यः भारतेन सातत्येन चतुर्थवारं विजयः बांग्लादेशं विरुध्य 7 धावनाङ्कैः सम्प्राप्तः। प्रियाः श्रोतारः, संस्कृत जगता सम्बद्धैः विभिन्न क्रियाकलापैः सम्मिलितस्य संस्कृत साप्ताहिकी इति विशिष्ट कार्यक्रमस्य प्रसारणम् आकाशवाण्याः FM गोल्ड प्रवाहिकातः शनिवासरे मध्याह्ने 20 निमेषाधिकैकवादनतः भविष्यति। एषः कार्यक्रमः पुनः रविवासरे अपि तस्मिन्नेव काले श्रोतुं शक्यते इति वार्ताः।